कृतम्। अधुना द्रष्टुं शक्यते? शक्यते शक्यते। इतः प्राक् अस्माभिः इदं दृष्टं यत् काम्पौण्ड् जनरेशन् अनन्तरं नव्यन्यायचित्रदीपिका इति विषये अस्माभिः किञ्चित् दृष्टम्। अत्र अस्मिन् सत्रे तावत् अद्यतनपाठे वयम् एतत् पश्यामः यत् संस्कृत कम्प्यूटेशनल् लिङ्ग्विस्टिक्स् एण्ड् नेचुरल् लैङ्ग्वेज् प्रोसेसिङ्ग् अनयोः मध्ये भेदः वस्तुतः वर्तते वा न वा इति एतत् सर्वं किञ्चित् वयं पश्यामः। So firstly, I would like to introduce the concept called Sanskrit computational linguistics and natural language processing, as we have already discussed. And Sanskrit computational linguistics tools are there. Some tools we have discussed also, we have seen. And fourth one also we have discussed Sanskrit component generator, and finally the computation part. So here, the first question may rise that what is linguistics? And what is computational linguistics? And the third one is what is Sanskrit computational linguistics, right? So we will discuss one by one. So linguistics, what is the concept of linguistics? So linguistics is the scientific study of a language. Basically, it deals with the rules, some systems and theories of and principles of human languages. So this is all about the linguistics. So in general definition, नाम भाषाणाम् अध्ययनं कीदृशम् अध्ययनं तत्र तत्र नियमाः कथं वर्तन्ते अनन्तरं तत्र सिद्धान्ताः कथं वर्तन्ते भाषाणां मध्ये भेदाः वर्तन्ते वा तत्सर्वम् अस्मिन् क्षेत्रे वयं द्रष्टुं शक्ष्यामः। लिङ्ग्विस्टिक्स् इत्यस्य प्रयोजनं किमपि अस्ति वा न वा इति प्रश्नः उदेति। एवं तत्र प्रयोजनं किमस्ति इत्युक्ते लिङ्ग्विस्टिक्स् studies the nature of language and tries to establish a theory of language and describes language in the light of the theory established. Hello? अत्र भाषायाः स्वरूपं किमस्ति तत्र theories वर्तन्ते। अधुना एकम् उदाहरणं वदामि। कन्नडभाषा मया ज्ञातव्या चेत् तत्र वर्णक्रमः अनन्तरं तत्सर्वं पश्यामि। अनन्तरं सामान्यतया यदि वयं पश्यामश्चेत् तेलुगुभाषायां पकारः यत्र भवति कन्नडभाषायां हकारः भवति। पाल् पाल् इति उच्यते, मिल्क् इत्यस्य पाल्, कन्नडभाषायां हाल् इति उच्यते। तर्हि अहम् एकं थियरी लिखामि। I will propose a theory that whenever you find a word starts with pakara in Telugu, most probably that will be replaced by hakara in Kannada. So this is called a theory, right? नाम अस्माकं पार्श्वे रूल्स् वर्तन्ते, अनन्तरं सिद्धान्तं तावत् उपस्थापयामः। कथम् उपस्थापयामः इत्युक्ते लिङ्ग्विस्टिक्स् माध्यमेन। तत्र अपवादाः वर्तन्ते वा न वा इति एतत् सर्वं दृष्ट्वा अस्माभिः एतत् सर्वं कर्तुं शक्यते। अनन्तरं तस्याः भाषायाः अवगमोऽपि सम्यक् भवितुम् अर्हति। एवमेव अन्येपि केचन नियमाः वर्तन्ते वा न वा इति एतत् सर्वमपि वयं द्रष्टुं शक्ष्यामः। तदेव मुख्यम् उद्देश्यं वर्तते। अनन्तरं अत्र कोर् ब्राञ्चस् आफ् लिङ्ग्विस्टिक्स् नाम के वर्तन्ते इत्युक्ते फोनेटिक्स् भवति, फोनालजि भवति, मोर्फालजि, सिन्टाक्स्, सिमेण्टिक्स्, प्राग्मेटिक्स्। एतत् सर्वमपि अस्माभिः दृष्टमेव। पुनरेकवारं वदन् अस्मि, अत्र संशयाः सन्ति चेत् भवन्तः प्रष्टुम् अर्हन्ति। एवम् अतः अत्र अधिकं समयं न यापयामि। अधुना कम्प्यूटेशनल् लिङ्ग्विस्टिक्स् विषये वयं पश्यामः। सो लिङ्ग्विस्टिक्स् नाम किमस्ति इति वयं ज्ञातवन्तः। And what about computational linguistics? So computational linguistics is a branch of linguistics concerned with the statistical or rule-based processing of natural language by using the techniques of computer science. कः अर्थः इत्युक्ते अधुना वयं पश्यामश्चेत् तत्र एकस्मिन् क्षेत्रे अवान्तर डिसिप्लिन्स् भवन्ति, नाम एरियास् भवन्ति।
उदाहरणार्थमेव पश्यामः, लिङ्ग्विस्टिक्स् एव स्वीकुर्मः। तत्र सोशियो लिङ्ग्विस्टिक्स्, हिस्टारिकल् लिङ्ग्विस्टिक्स्, थियरटिकल् लिङ्ग्विस्टिक्स्, अनन्तरं कम्प्यूटेशनल् लिङ्ग्विस्टिक्स्, एतत् सर्वं नाम ब्राञ्चस् भवन्ति। तत्र हिस्टारिकल् लिङ्ग्विस्टिक्स् इत्युक्ते तत्र भाषाणां तत्र सिङ्क्रनिक् स्टडी, डैक्रनिक् स्टडी एतत् सर्वं भवति। अनन्तरं सोशियल् लिङ्ग्विस्टिक्स् मध्ये तत्र डैलेक्ट्स् नाम माण्डलिकानां तत्र तत् विषये चर्चा भवति। एवमेव कम्प्यूटेशनल् लिङ्ग्विस्टिक्स् यदि स्वीकुर्मश्चेत् अत्र किं भवति इति प्रश्ने अत्र उच्यते इट् कन्सर्न् वित् स्टाटिस्टिकल् आर् रूल् बेस्ड् मॉडलिंग। नाम यन्त्रमाध्यमेन अस्माभिः स्टाटिस्टिक्स् उपयुज्य वा नास्ति रूल् बेस्ड्। रूल् बेस्ड् इत्युक्ते अत्र मया एतत् वक्तव्यमस्ति। रूल् इत्युक्ते ग्रामर् इति सामान्यतया अर्थः स्वीक्रियते, किन्तु रूल् बेस्ड् इत्यस्य कः अर्थः इत्युक्ते भवतां पार्श्वे एकं पुस्तकं नाम टेस्ट् अस्ति। Assume that you have a test which consists of some 20,000 sentences and all other things. कदा किं भवति, कदा केन सम्बन्धेन तत्र अन्वयति इति भवन्तः रूल्स् लिखन्ति। ग्रामर् नास्ति, तत्र रूल्स् स्वयं भवन्तः एवं चिन्तितवन्तः नियमान्, अतः भवन्तः लिखितवन्तः, अनन्तरं यन्त्रं तावत् तत् परिष्करोति। नाम यन्त्रेण अस्माभिः तत्सर्वम् औट्पुट् अभीष्टं प्राप्तुं शक्यते। किन्तु ग्रामर् इत्युक्ते तत्र आदौ एव तत्र नियमाः रचिताः। उदाहरणार्थं पाणिनीव्याकरणं स्वीकुर्मश्चेत् तत्र नियमाः वर्तन्ते, अस्माभिः पुनः लेखनस्य अपेक्षा नास्ति। अतः रूल् बेस्ड् इत्युक्ते अस्माभिः लिख्यते तत् सर्वं दृष्ट्वा अवलोक्य। किन्तु ग्रामर् बेस्ड् इत्युक्ते तावत् एक्सिस्टिङ्ग् ग्रामर्स् वर्तन्ते, तानि व्याकरणानि उपयुज्य अस्माभिः एतत् सर्वं क्रियते। भवतु अयमेव भेदः वर्तते। कस्य एतत् सर्वं करोति नाम इत्युक्ते नेचुरल् लाङ्ग्वेज् यद् भवति, नाम वयम् अधुना अत्र तेलुगु वा भवतु, कन्नड वा भवतु, मलयाळं वा भवतु, तमिळ् वा भवतु, अन्याः भाषाः भवन्ति। तासां भाषाणां विषये तावत् अस्माभिः एतत् सर्वं कार्यं कर्तुं शक्यते। मॉडलिंग इत्युक्ते प्रोसेसिंग कस्य सहजभाषा नाम नेचुरल् लाङ्ग्वेज् इत्यस्य। कथम् इत्युक्ते अत्र कंप्यूटर साइंस मध्ये टेक्निक्स् वर्तन्ते, तेषां उपयोगः कः इति वयं द्रष्टुं शक्नुमः अस्मिन् क्षेत्रे। एवमेव अत्र पश्यन्तु, कंप्यूटेशनल लिंग्विस्टिक्स् नाम भाषाविषयकज्ञानमपि अपेक्षितं, नाम भाषाशास्त्रविषयकं ज्ञानम् अपेक्षितम्, एवमेव सङ्गणकविषयकमपि ज्ञानम् अपेक्षितम्। अतएव कंप्यूटेशनल लिंग्विस्टिक्स् इति अस्य नाम वर्तते। अत्र पर्पस् किमस्ति इति द्रष्टव्यं खलु। The main aim of the computational linguistics is to utilize machines to process human languages. नाम human languages याः भाषाः वर्तन्ते, तासां भाषाणां तावत् यन्त्रमाध्यमेन अस्माभिः कार्यं किमपि कर्तुं शक्यते वा, यन्त्रम् उपयुज्य तत्र प्रोग्राम्स् तत्सर्वं विलिख्य यन्त्रेण तावत् वयं सम्भाषणं कर्तुं शक्नुमः वा न वा इति तत्सर्वम् अत्र अस्मिन् क्षेत्रे विशिष्य कर्तुं शक्यते। वस्तुतस्तु इदं तावत् नेचुरल लैंग्वेज प्रोसेसिंग इत्यत्र अंतर्भवति इति केषाञ्चन अभिप्रायः। That's what I have mentioned, that computational linguistics is a part of natural language processing. आचार्यः किमपि एवं श्रूयते मध्ये गतं तत् कुतः अस्तु अस्तु तदेव नेचुरल लैंग्वेज प्रोसेसिंग विषये भवन्तः सर्वेपि जानन्ति खलु। नेचुरल लैंग्वेज प्रोसेसिंग उपयुज्य अस्माभिः
यन्त्रान् तावत् अवगमयितुं नाम यन्त्राणि यानि वर्तन्ते तानि अवगमयितुं वयं शिक्षामः। तत्र इन्फर्मेशन् एक्स्ट्राक्षन्, टेक्स्ट् समरैजेशन्, क्वेश्चन् आन्सरिङ्ग्, इन्फर्मेशन् रिट्रीवल् एतत् सर्वं भवति इति मया इतः प्राक् पाठितम्। यदि भवताम् अत्र संशयाः सन्ति चेत् पृच्छन्तु। सन्ति संशयाः? अग्रे गच्छामः। एप्लिकेशन्स् ऑफ एनएलपी अपि अस्माभिः दृष्टं। मेशिन् ट्रान्स्लेशन् किं भवति, ओसीआर किं भवति, ऑप्टिकल कैरेक्टर रिकग्निशन, अनन्तरं सेंटिमेंटल एनालिसिस। सेंटिमेंटल एनालिसिस इत्युक्ते भवन्तः मेल्स् दृष्टवन्तः स्युः, तत्र यत्किमपि भवन्तः सर्च कुर्वन्ति चेत् तत् डेटा एकस्य पार्श्वे भवितुम् अर्हति। तद् दृष्ट्वा किम् अपेक्षितम्, एवम् अनन्तरं भवतां किमपि अपेक्षितं वा, अनन्तरं भवतां तत्र किं शिरोवेदना वर्तते, भवन्तः गूगल मध्ये दृष्टवन्तः, तत्सर्वं तत्र तद् दृष्ट्वा एडवर्टैस्मेण्ट्स् आगच्छन्ति। अनन्तरं एतत् सर्वमपि तत्र भवन्तः द्रष्टुं शक्नुवन्ति। सेंटिमेंटल एनालिसिस इत्युक्ते तत्र भवतां मूड् कथं वर्तते, एवं भवन्तः अधुना चिन्तयन्तु फेसबुक मध्ये ऐ एम् नाट् फीलिंग वेल् इति किमपि भवन्तः कृतवन्तश्चेत् तत्र एमोजीस् आटोमेटिकली तत् सर्वं कथं एतत् सर्वमपि तत्र भवितुम् अर्हति। अनन्तरं स्पेल् चेकर्स् विषये वक्तव्यं चेत् भवन्तः माइक्रोसॉफ्ट वर्ड मध्ये दृष्टवन्तः स्युः। भवन्तः यत्किमपि पदं लिखितवन्तः आङ्ग्लभाषायां, तत्र दोषाः वर्तन्ते चेत् ऑटोमेटिकली इट विल चेक द स्पेलिंग, राइट? तद् विषये तत्र विचारः कृतः। स्पीच सिंथेसिस, नाम स्पीच सिंथेसिस इत्युक्ते तत्र स्पीच टू टेक्स्ट यद् भवति खलु तस्य, अनन्तरं कथं यन्त्राय वयम् अवगमयितुं शक्ष्यामः। नाम स्पीच टू टेक्स्ट इति नास्ति, गूगल असिस्टेंट यदि भवन्तः पश्यन्ति चेत् तत्र यदि भवन्तः वदन्ति चेत् तत् अभिजानाति, तदेव स्पीच सिंथेसिस इति उच्यते। अनन्तरं मॉर्फोलॉजिकल जनरेटर्स एंड एनालाइजर्स एतत् सर्वं वयं दृष्टवन्तः। वर्ड्स एंड डिसएम्बिगुएशन विषये अपि वयं दृष्टवन्तः। अधुना आचार्यः सेंटिमेंटल एनालिसिस एकवारमपि वदति वा? कुत्र? सेंटिमेंटल एनालिसिस। सेंटिमेंटल एनालिसिस इत्युक्ते भवन्तः यत्र कुत्रापि अधुना पश्यन्तु, सामान्यतया भवतां मूड् विषये उच्यते एतत्। नाम क्रुद्धाः सन्ति, तत् सर्वं मेल् लिखितवन्तः, किमपि वर्तते, तत्र किं भवति इत्युक्ते भवतां किमस्ति तत्र कथं वक्तव्यं, स्वभावः कथं वर्तते तस्मिन् समये। अनन्तरं ऐ एम् फीलिंग what तत्र ज्ञातं। महान् to express the feelings, to express the feelings. ज्ञातं। yes, एतत् सर्वमपि तत्र यन्त्रमाध्यमेन एतत् सर्वं वयं प्रकटयितुं शक्ष्यामः। एवं न केवलम् एतदेव, इतोपि अन्ये विषयाः वर्तन्ते। एवम् अधुना डिफरेन्स् बिट्वीन् कम्प्यूटेशनल लिंग्विस्टिक्स एंड नेचुरल लैंग्वेज प्रोसेसिंग। So even though it is a part of NLP, computational linguistics, but there is a slight difference. What is the difference? Kaha bhedah ityukte, computational linguistics gives emphasis on linguistics. It develops computational tools or methods to answer scientific questions of linguistics. Modeling a language, modeling nama processing, nama artificial language यद् भवति तद् उपयुज्य अस्माभिः सहजभाषायाः प्रक्रिया कथं भवति इति वयं द्रष्टुं शक्ष्यामः। Modeling the grammar of a language, grammar यद् भवति तस्य processing कथं कर्तव्यम्, एकस्याः भाषायाः व्याकरणं स्वीकृत्य अस्माभिः यन्त्रमाध्यमेन कथं वा कर्तुं शक्यते इति एतस्मिन् विषये अत्र
विचारः भवति मॉडलिंग सेमांटिक्स नाम अर्थविषयक विचाराः ये वर्तन्ते तेषां यन्त्रमाध्यमेन कथं वयं यन्त्रे कथम् अनुप्रयोगं कर्तुं शक्नुमः इति एतत् सर्वं द्रष्टुं शक्यते नाम एतावन्ति एव इति न इतोपि वर्तन्ते मुख्यरूपेण नाम एतत् चतुष्टयं मया अत्र निर्दिष्टं 4 सोपानानि तानि तावत् उपयुक्तानि भवन्ति अनन्तरं NLP विषये किं वक्तव्यम् इत्युक्ते NLP's emphasis is on processing. It involves the analysis or generation of a language. अत्र तावत् भाषा विषये वर्तते भाषाशास्त्र विषयक संशयाः वर्तन्ते तेषां विषये अत्र दृष्टिः दीयते कंप्यूटेशनल लिंग्विस्टिक्स मध्ये अत्र लैंग्वेज प्रोसेसिंग कथम् अस्माभिः यन्त्राय अवगमयितुं शक्यते इति एतत् सर्वम् अत्र अस्मिन् क्षेत्रे हेलो विचारादिकम् अत्र अस्मिन् क्षेत्रे प्रवर्तते अत्र NLP इत्यस्य अत्र पश्यन्तु बिल्डिंग एफिशिएंट पार्सर्स नाम तत्र विश्लेषणादिकं तावत् अत्रैव अन्तर्भवति अनन्तरं डेवलपिंग बेटर इंटरफेसेस नाम इंटरफेसेस इत्युक्ते साक्षात् किमपि मया टूल निर्मितं तस्य इंटरफेस एकं निर्मीयते चेत् अन्ये तावत् जनाः तत् कथम् उपयोक्तुं शक्ष्यन्ति एतत् सर्वं मनसि निधाय अस्माभिः तत् सर्वं निर्मीयते अधुना संस्कृत कंप्यूटेशनल लिंग्विस्टिक्स विषये पश्यामः वै संस्कृत कंप्यूटेशनल लिंग्विस्टिक्स पश्यन्तु ग्रीक लैटिन भाषाः वर्तन्ते प्राचीन भाषाः तत्र एकः सिद्धान्तः वर्तते यत् पाश्चात्याः न अङ्गीकुर्वन्ति किम् अत्र संस्कृत भाषा प्राचीन भाषा इति वयं वदामः ते तावत् न अङ्गीकुर्वन्ति ग्रीक अनन्तरं लैटिन भाषा प्राचीन भाषा इत्येव वदन्ति अतः ते किं कृतवन्तः इत्युक्ते these 3 are sister languages Greek Latin and Sanskrit these 3 have emerged from a language called X नाम एका भाषा वर्तते ततः एताः तिस्रः भाषाः आगताः इति तेषां सिद्धान्तः नाम एवं वदन्ति वस्तुतस्थितिः पश्यामश्चेत् तथा नास्ति अस्तु तस्मिन् विषये अहं न गच्छामि न अधुना विचारादिकं मास्तु तत्र compared to Greek and Latin we have some 1000 times corpus I mean greater than those 2 languages whatever they have that corpus or corpora is 1000 times greater I mean our Sanskrit language has that corpus which is 1000 times greater than those 2 languages nama Greek Latin भाषा द्वये तावत् यत् साहित्यं वर्तते यत् टेक्स्ट् वर्तन्ते तत् संस्कृत भाषया तावत् तुलना कर्तुं न शक्यते यतोहि संस्कृत भाषायां तावत् बहवः ग्रन्थाः वर्तन्ते ग्रीक लैटिन भाषासु न वर्तन्ते अतः संस्कृत कंप्यूटेशनल लिंग्विस्टिक्स कुतः आरब्धम् इत्युक्ते मैन्युस्क्रिप्ट्स् एक्सेस् कर्तुम् अनन्तरं मैनेजमेंट ऑफ ह्यूज कॉर्पोरा अस्माकं पार्श्वे संस्कृत भाषा संपत्तिः बहु अधिका वर्तते अतः तत् कथम् अस्माभिः एतत् सर्वम् एक्सेस् कर्तुं शक्यते तस्य प्रोसेसिंग कथं कर्तुं शक्यते इति एतस्मिन् विषये विचारः अपेक्षितः अतः संस्कृत कंप्यूटेशनल लिंग्विस्टिक्स इति नामकरणं कृतं तत्र इन्फ्लुएन्स् ऑफ ओरल ट्रेडिशन ऑन राइटिंग नाम आदौ मौखिकी परंपरा आसीत् तदेव अत्र लेखन परंपरायां तत् वयं द्रष्टुं शक्नुमः अनन्तरम् अत्र नीड् एंड एक्सेसर इत्युक्ते पश्यन्तु किं भवति इत्युक्ते न केवलं ट्रान्स्लेशन् तत्सर्वं भवति अपि च भवन्तः स्वीयान् अभिप्रायान् तत्र प्रकटीकर्तुं शक्नुवन्ति एक्सेसर माध्यमेन अनन्तरम् अस्मिन् क्षेत्रे किं भवति इत्युक्ते अंडर्स्टैंडिंग नाम अवगमस्य विषये तत्र एम्फसिस् दीयते अवधारणं तत्सर्वं दीयते अपि च संस्कृत हैज इट्स ओन फुल फ्लेज्ड व्याकरण अन्य या कापि वा भाषा भवतु तत्र व्याकरणम् एवं नास्ति
नाम तेलुगु तमिल कन्नड मलयाळं तथा व्याकरणं नास्ति। अनन्तरं पाणिनीय व्याकरणं यदि पश्यामश्चेत् न केवलं लौकिक उदाहरणानां विषये तैः तत्र सूत्राणि रचितानि, अपि तु वैदिकानां प्रयोगानां विषये तैः सूत्राणि रचितानि। अतः फुल फ्लेज्ड व्याकरण इति संस्कृत has its own full fledged व्याकरण इत्यस्य अयमेव अभिप्रायः। व्याकरण is very near to mechanical treatment। अस्य कः अर्थः इत्युक्ते व्याकरणशास्त्रं यद् वर्तते, व्याकरणं यद् वर्तते संस्कृतभाषायां पाणिनीयव्याकरणं वर्तते, तद् उपयुज्य नाम तस्य उपयोगः यन्त्रमाध्यमेन सुलभतया कर्तुं शक्यते। यतोहि पाणिनीय व्याकरणे तावत् तत्र स्टेप्स् ये वर्तन्ते तेषां तत्र ज्ञानं बहु नाम इट इज सिमिलर टू द अल्गोरिथम इन कंप्यूटर्स। अतः इदं तावत् बहु उपयोगाय भवति इति अभिप्रायः। थियरीज ऑफ वर्बल कॉग्निशन प्रोवाइड ए साउंड थियरी ऑफ एनालिसिस। अत्र थियरीज ऑफ वर्बल कॉग्निशन इत्यस्य शाब्दबोधः, शाब्दबोध विषये तावत् अत्र महती चर्चा वर्तते अस्माकं संस्कृत भाषायां। तत् भाषा विश्लेषणाय उपकरोति। शाब्दबोध सिद्धान्ताः ये वर्तन्ते तेषां सिद्धान्तानां तत्र अनुप्रयोगः अस्माभिः कर्तुं शक्यते। यूटिलाइजेशन ऑफ दिस व्याकरण एंड थियरीज फॉर कंप्यूटेशन फॉर संस्कृत एंड फॉर अदर लैंग्वेजेस। नाम इदं व्याकरणशास्त्रम् उपयुज्य अस्माभिः प्रोग्राम विलिख्य तस्य अनुप्रयोगः अन्यासु भाषासु कर्तुं शक्यते। इदमेव एकं मुख्यम् उद्देश्यं वर्तते। अनन्तरं मॉडलिंग द अष्टाध्यायी। अष्टाध्यायी इत्यस्य प्रोसेसिंग कथं कर्तुं शक्यते एतत् सर्वं यन्त्रमाध्यमेन। किं सम्पूर्ण अष्टाध्यायीं वयं तावत् यन्त्रमाध्यमेन प्रोग्राम रूपेण तत्र लिखितुं शक्नुमः, येन यः कोऽपि यन्त्रमाध्यमेन सह तत् अवगन्तुं शक्नोति उत न इत्यस्मिन् विषये अधुना शोधकार्यं तत्र प्रचलति सर्वत्र देशविदेशेषु। अनन्तरं अन्ततो गत्वा किमस्ति इत्युक्ते संस्कृत कंप्यूटेशनल लिंग्विस्टिक्स डील्स विथ द यूज ऑफ इंडियन ग्रामेटिकल थियरीज फॉर कंप्यूटेशंस एंड यूज द एनएलपी टेक्निक्स और मेथड्स टू एनालाइज एंड सिंथेसाइज द संस्कृत टेक्स्ट। नाम अत्र कंप्यूटेशनल लिंग्विस्टिक्स मध्ये भाषाशास्त्र सिद्धान्ताः ये वर्तन्ते तेषाम् उपयोगः अत्र क्रियते। अनन्तरं एनएलपी टेक्निक्स ये वर्तन्ते तेषामपि उपयोगः। अनन्तरं संस्कृत कंप्यूटेशनल लिंग्विस्टिक्स इति उक्तत्वात् तत्र संस्कृतभाषायां ये सिद्धान्ताः वर्तन्ते तेषामपि अनुप्रयोगः अत्र वयं कर्तुं शक्ष्यामः। अत्र संस्कृत कंप्यूटेशनल लिंग्विस्टिक्स मध्ये टूल्स अस्माभिः निर्मितानि सन्ति। जॉइनर, स्प्लिटर, मॉर्फोलॉजिकल एनालाइजर एंड जनरेटर, मिशन ट्रांसलेशन, पार्सर, समस्तपद उत्पादिका, न्यायचित्र दीपिका, नॉलेज नेट ऑफ अमरकोश। एतत् सर्वं एतत् प्राक् दर्शितं मशीन ट्रांसलेशन अनन्तरं मॉर्फोलॉजिकल जनरेटर एनालिसिस। पुनरेकवारं मध्ये दर्शयामि। एतत् सैट् वर्तते sanskrit.uhvd.ac.in इति। अत्र भवन्तः टूल्स प्रति गच्छन्ति चेत् मॉर्फोलॉजिकल एनालाइजर भवति। अत्र नुदन्ति चेत् एतत् डायलॉग बॉक्स आगच्छति। अत्र these are various transliteration schemes। नाम रामः इति मलयाळ भाषायां रामः इति लिखितुं शक्नुवन्ति भवन्तः, किन्तु एकनिमेषं क्लेशः वर्तते। तत्र अस्तु ट्रांसलिटरेशन एव दर्शयामि, तेन भवताम् अवगमः भवति। अत्र पश्यन्तु, रामः इति। एतत् दृष्ट्वा किमपि ज्ञायते वा किं लिखितम् इति? आ इत्यस्य स्थाने ए कैपिटल अभवत्, रामः इत्यस्य स्थाने एच विसर्गं सूचयति, एवं वा? अत्र पश्यन्तु, रामः गृहं गच्छति इति मया लिखितं। तत्र अस्मिन् नोटेशन मध्ये वर्तते।
न आचार्याः गच्छति इत्यत्र पश्यन्तु त्रुटिः जाता। नास्ति त्रुटिः नास्ति, रामः गृहं गच्छति इति वर्तते संस्कृतभाषायां। न अत्र आङ्ग्ले अत्र आङ्ग्ले नास्ति इदम्, इदम् एकं नोटेशन् अस्ति, तस्य W अल्फाबेटिक् इति उच्यते। तस्य किमस्ति इत्युक्ते स्क्रिप्ट्, ट्रान्स्लेशन् नास्ति, ट्रान्स्लिटरेशन् वर्तते। यु आर् रैटिङ्ग्, यु आर् ट्रान्स्लिटरेटिङ्ग् ए स्क्रिप्ट्, a particular sentence from one script to another script. गच्छवि तदेव तदेव भोः, मया तदेव वदन् अस्मि, तत्र दोषः इति न, तत्र तकारस्य विषये दकारः नाम किं, you have to represent that takara by using W. ओके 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 गृहमित्यत्र अपि GQ सत्यं Q इत्यस्य ऋकारः इति. So Okay. that is some convention actually. Okay. आम् एतत् द्रष्टुं शक्नुवन्ति वा? शक्यते द्रष्टुं शक्यते उत शक्यते न? शक्यते अत्र पश्यन्तु, अकारः देवनागर्यां लिखितः, तत्र IIST इत्युक्ते रोमन्, अनन्तरं VH इति एकं नोटेशन् वर्तते, KH इति, अनन्तरं WX मध्ये आ इत्यस्य एवं लिख्यते A इति। आ इत्यस्य पश्यन्तु अत्र डायक्रिटिक्स् मध्ये ए उपरि बार्, अत्र डबल् ए लिख्यते, अनन्तरं कैपिटल ए लिख्यते दीर्घस्य विषये। representation, various types of representations of a particular script, that is called transliteration. ओके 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 अवगमः जातो वा न वा? ओके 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 अवगमः जातः। लिप्यन्तरीकरणम् इति। ओके, आम् भवति। अधुना पश्यन्तु, अहं देवनागर्यां तावत् अहं लिखितुं न शक्नोमि, एवम् अहं देवनागर्यां लिखितुं न शक्नोमि, किन्तु ऐ नो डायक्रिटिक्स् रोमन्। रामः सीता सीता वेगेन आपणम् अत्र पश्यन्तु, सीता वेगेन वेगेन आपणं गच्छति इति मया लिखितम्। अहं देवनागरी एतत् कीबोर्ड मध्ये असाइन कृत्वा स्थापितमस्ति वा? एतत् मम कीबोर्ड मध्ये, मम कीबोर्ड मध्ये अस्ति एतत् सर्वम्। अत्र पश्यन्तु, सीता वेगेन आपणं गच्छति इति मया लिखितम्। ऐ डोंट नो हाउ टू राइट दिस इन देवनागरी। तर्हि तेषां किन्तु तेषाम् उपयोगः नाम तेभ्यः तत् अपेक्षितम्, अतः तादृशानां जनानाम् उपयोगाय भवति इति मनसि निधाय इदं साधनं निर्मितम्। अत्र किमस्ति, अहं तावत् एकं जानामि, किमस्ति, रोमन् डायक्रिटिक्। इदं तावत् रोमन् डायक्रिटिक् इति सर्वे अङ्गीकुर्वन्ति खलु। अस्य देवनागर्यां परिवर्तनं क्रियते। स्लो अस्ति इति भावयामि। अत्र पश्यन्तु, किम् आगतं वा न वा? आगतम् आगतम्। किन्तु क्लेशः वर्तते, अत्र गच्छति इति मया अत्र दोषः आचरितः, अतः अत्र H स्थापनीयमस्ति। अधुना सम्यक् सम्यक्। अधुना अवगमः जातो वा न वा अस्य उपयोगः कथं भवति इति? ज्ञातः। आम् आम् यदि भवन्तः अधुना कुत्रचित् रोमन् मध्ये लेखनीयं, डायक्रिटिक्स् भवद्भिः उपयोक्तव्यमस्ति। कथं तत् कर्तुं शक्यते? भवतां कीबोर्ड मध्ये नास्ति तत् सर्वं, यू हैवंट एनेबल्ड।
तर्हि भवन्तः अत्र आगत्य टैप् कुर्वन्तु देवनागर्याम्। एवं देवनागर्यां टैप् कुर्वन्ति चेत् अत्र टैप् कृत्वा देवनागरी इति यदि क्लिक् कुर्वन्ति कृष्णः मधुरायां वेणुवादनं करोति इति इदं वाक्यं वर्तते। कृष्णः मधुरायां वेणुवादनं करोति इति अस्य डायक्रिटिक्स् मध्ये द्रष्टव्यमस्ति। सो आदौ इदं कस्यां लिप्यां वर्तते इति चिन्तयन्तु। देवनागर्यां वर्तते। अनन्तरम् अभीष्टं किमस्ति तत् अत्र चिन्वन्तु। अनन्तरं ट्रान्स्लेटरेट् इति यद् वर्तते तस्य उपरि नुदन्तु। तदा किं भवति? कृष्णः मथुरायां वेणुवादनं करोति इति। ज्ञातं कथम् आगच्छति इति? उपयोगः अस्ति न? अस्ति वा? महानुपयोगः एतद् ऐ ट्रान्स्लेटर् नाम साफ्ट्वेर् मध्ये अपि अस्ति आचार्याः। एवं, किन्तु अन्ये न जानन्ति खलु। एवम्। एतत् अत्र पश्यन्तु, न केवलं डायक्रिटिक्स्, अत्र अन्य नोटेशन्स् ये वर्तन्ते डबल् एक्स् प्रोग्राम् कृते उपयुज्यते अस्माभिः। ऐ ट्रान्स् अपि एकं नोटेशन् अस्ति, वेल्2एस् इति एकं नोटेशन् अस्ति, SLP इति संस्कृत लैब्ररी प्रोजेक्ट्, SLP नाम पीटर् शार्फ् इति वर्तते, तेन निर्मितमस्ति। अनन्तरं क्योटो हारोड् इति, एतत् सर्वमपि उपयुज्यते कुत्रचित् प्रदेशेषु। अस्माकं भारते तावत् देवनागरी बहु उपयुज्यते, क्वचित् रोमन् डायक्रिटिक् अपि, किन्तु एतत् सर्वं नोपयुज्यते। ये प्रोग्रामिङ्ग् कुर्वन्ति तेषाम् अत्र उपयोगः भवति डबल् एक्स् अल्फाबेटिक्। अहम् एतत् त्रयमपि उपयुञ्जे, इदमपि जानामि, किन्तु अधिकतया एतेषां त्रयाणामेव उपयोगः क्रियते मया। अतः अन्येषामपि उपयोगः भवितुम् अर्हति खलु, अतः एतत् सर्वं कृतम्। अधुना भवतां पार्श्वे एकं टेस्ट् वर्तते, तत् अन्यस्यां लिप्यां वर्तते, तस्य लिप्यन्तीकरणं कथं वा कर्तुं शक्यते इति यदि चिन्ता भवति चेत् अत्र आगत्य भवन्तः तत् कर्तुं शक्ष्यन्ति। इदमेकं लिपि परिवर्तनम् इत्यस्य कार्यमस्ति। अनन्तरं पदविश्लेषिका इति अस्ति, तद्विषये पश्यन्तु, अत्र तदेव अस्ति। अत्र एतत् भवन्तः चेतुं शक्नुवन्ति। अत्र अहं देवनागर्यामेव लिखामि अधुना। रामः इत्येव स्वीकुर्मः। रामः इति वर्तते, देवनागर्यामेव वर्तते रामः इति। अत्र सबमिट् क्रियते चेत् अत्र पश्यन्तु, एनालिसिस् द्वयम् आगतं, विश्लेषणद्वयम्। एतत् मार्फोलाजिकल् एनालैजर्। राम इति पुंलिङ्ग प्रथमाविभक्ति एकवचनं रूपमस्ति। एवं राधातोः कर्तरि प्रयोगे लट्लकारे उत्तमपुरुष बहुवचनं रूपम् इदं भवति रामः इति। राति रातः रान्ति, रासि रातः रात, रामि रामः रामः। एवं तर्हि एतत् सर्वं भवन्तः द्रष्टुं शक्नुवन्ति। यदि भवतां शब्दविषयकः संशयः वर्तते चेत् तत् अत्र आगत्य द्रष्टुं शक्नुवन्ति। अत्र राम इति ब्लू कलर् मध्ये अस्ति खलु, तस्य उपरि एवं नुदन्ति चेत् तत्र रूपाणि दर्शयति, रामः रामो रामः इत्येवं रूपेण। अनन्तरं राम इत्यत्र भवन्तः यदि क्लिक् कुर्वन्ति चेत् इदम् आगच्छति, अमरकोशे, आप्टे डिक्षनरी, मोनिर् विलियम्स् डिक्षनरी, हेरिटेज् इति। अत्र राम इत्यस्य अर्थः कः इति ज्ञातुं शक्नुवन्ति। अधुना आप्टे डिक्षनरी पश्यामः। आप्टे डिक्षनरी मध्ये राम इति विशेषणं वर्तते इति एकः अर्थः अत्र लिखितः। अनन्तरं राम पुंलिङ्गरूपमपि भवति इति उच्यते। तस्य अर्थः कः? दशरथ और कौशल्या का पुत्र नाम संस्कृत हिंदी डिक्षनरी अस्ति इदम्। एवं मोनिर् विलियम्स् मध्ये किमस्ति इति द्रष्टुं शक्नुवन्ति भवन्तः। अत्रापि राम इति त्रिष्वपि लिङ्गेषु वर्तते, मैस्कुलिन्, फेमिनिन्, न्यूटर्। तस्य कः अर्थः इति अत्र लिखितमस्ति। अनन्तरम् अत्र अर्थाः बहवः वर्तन्ते, एतत् सर्वं भवन्तः द्रष्टुं शक्नुवन्ति। हेरिटेज् इति फ्रेञ्च् डिक्षनरी वर्तते, संस्कृत फ्रेञ्च् डिक्षनरी। राम तस्य कः अर्थः फ्रेञ्च् भाषायाम् इति तत्र जेरार्ड् ह्यूये इति कश्चन विद्वान् वर्तते, तेन एतत् सर्वं कृतम्।
अमरकोशे कः अर्थः राम इत्यस्य इति भवन्तः द्रष्टुं शक्नुवन्ति। राम इत्यस्य अर्थः कः? बलभद्रः इति कश्चन अर्थः वर्तते। राम इति कश्चन मृगभेदः सिंहादिवर्गे वर्तते। एवं कृष्णवर्गे राम इति शब्दः वर्तते। नाम कृष्ण राम इत्यस्य अर्थः कः? कृष्ण, ब्लैक कलर्ड। मनोरमम् इत्यस्मिन् अर्थे राम इति शब्दः प्रयुक्तः। एवं रूपेण भवन्तः द्रष्टुं शक्नुवन्ति। अत्र रा इति विषये भवन्तः ज्ञातुं शक्नुवन्ति कथं भवति। राति रातः रान्ति रासि रातः रातः रामि रावः रामः रूपाणि सर्वाण्यपि दर्शयति। एवं किम् इदम् उपयोगः अवश्यं भवति इति अहं भावयामि। एवं खलु? निश्चयेन निश्चयेन। अवश्यम्। एतदनन्तरं सन्धिविषये पश्यामः। अत्र पश्यन्तु, सन्धिविषये किञ्चित् इतोपि कार्यं कर्तव्यमस्ति। सामान्यतया अत्र यत्किमपि पश्यन्तु भवन्तः। प्राएजते इति लिखितमस्ति। तत्र अत्र एतत् डैलाग् बाक्स् प्रथमपदस्य निमित्तं निर्मितमस्ति। अत्र तावत् द्वितीयपदं स्थापनीयमस्ति। अनन्तरम् एतत् देवनागर्यामेव अधुना मया लिख्यते। अनन्तरं सबमिट् क्रियते चेत् अत्र पश्यन्तु, प्रा इति प्रथमपदं वर्तते, द्वितीयपदं येजते इति, प्रयेजते इति समस्तरूपमस्ति, सन्धिरूपं पररूपसन्धिः इति। अत्र सन्धेः नाम लिख्यते पररूपसन्धिः इति। केन सूत्रेण अत्र अयं सन्धिः तत्र प्रवृत्तः इत्यस्मिन् विषये अपि अत्र लिख्यते। एङ्गि पररूपम् इति सूत्रमस्ति, सूत्रसङ्ख्या अपि अत्र लिख्यते। एवम् अत्र प्रोग्राम्स् अस्माभिः लिखितमस्ति, तन्माध्यमेन एतत् सर्वं कार्यं करोति। अनन्तरम् अत्र इदमेव पश्यामः, लक्ष्मीवान् शुभलक्षणः इति। अत्र अधुना भवन्तः वदन्तु कति रूपाणि भवितुम् अर्हन्ति लक्ष्मीवान् शुभलक्षणः इत्यत्र? कति रूपाणि भवितुम् कति सम्भावितानि रूपाणि भवितुम् अर्हन्ति? कोऽपि 1 2 3 4 5 6 how many possibilities? Custody, Stutvam. No, possibilities. I am asking possibilities. I am not asking the rules. Any random numbers? अस्तु, अत्र उच्यते, मया उच्यते 4 रूपाणि भवन्ति। किं तावन्ति भवन्ति वा इति एकवारं पश्यामः। पश्यन्तु, अत्र लक्ष्मीवान् शुभलक्षणः इति लक्ष्मीवान् इति प्रथमपदं, द्वितीयपदं शुभलक्षणः इति, संहितापदं किमस्ति? लक्ष्मीवान् शुभलक्षणः इति। अत्र सन्धिः कथं प्रवृत्तः इत्युक्ते आदौ तुगागमः, अनन्तरं श्चुत्वं, चर्त्वं, छत्वं, अनन्तरं लोपः। अत्र सूत्राणां क्रमः अपि लिखितः। आदौ शितुक् इति प्रवृत्तम्, अनन्तरं स्तोश्चनाशुः, अनन्तरं खरिच, अनन्तरं शश्चोटि, अनन्तरं झरोझरि सवर्णे इति। अत्र द्वितीयं किमर्थम् आगतम् इति पुनः प्रश्नः उदेति। किं भो, एतावता नाम अत्र बहूनि सूत्राणि प्रवृत्तानि खलु, पुनः किमर्थं द्वितीयम् इत्युक्ते अत्र आप्शनल् वर्तते, विकल्पः वर्तते। कस्य इत्युक्ते झरोझरि सवर्णे इति सूत्रं वैकल्पिकं शास्त्रं वर्तते। अतः यदि तत् सूत्रं प्रवर्तते चेत् तर्हि इदं रूपं भवति, न प्रवर्तते चेत् तर्हि लक्ष्मीवान् शुभलक्षणः इति अत्र चकारः तत्र दृश्यते। एवम् अनन्तरं चर्तपर्यन्तम् अस्ति, अनन्तरं छत्वपि वैकल्पिकः। एवं छत्वमपि विकल्पेन प्रवर्तते। अतः तत्पक्षे किं भवति इत्युक्ते लक्ष्मीवान् शुभलक्षणः इति। षष्ठोटि इति विकल्पेन प्रवर्तते। यदि तुगागमश्चुत्वश्चर्त्वम् इति प्रवर्तते चेत् किं भवति? इदं रूपं भवति लक्ष्मीवान् शुभलक्षणः इति। चर्त्वं न प्रवर्तते चेत्, यदि तुगागमः न प्रवर्तते, तुगागमोऽपि विकल्पेन प्रवर्तते, एवं
चर्त्वमपि विकल्पेन प्रवर्तते इति उच्यते चेत् अन्तिमं रूपं किं भवति? श्चुत्वे सति लक्ष्मीवान् शुभलक्षणः इति स्तोष्टनाशु इति मात्रं प्रवर्तते। किम् इदम् अवगतं? कथं यन्त्रं कार्यं करोति इति? आम् एतत् भवन्तः पश्यन्तु, अत्र संशयः भवन्ति चेत् पृच्छन्तु अनन्तरं कदाचित्। अनन्तरं सन्धि स्प्लिटर् विषये अधुना न वदामि, भवन्तः एव पश्यन्तु। न्यायचित्रदीपिका मया आदौ एव उक्तमस्ति। मार्फोलाजिकल् जनरेटर् नामरूपनिष्पादिका विषये एकवारं पश्यामः। अत्र पश्यन्तु, प्रातिपदिकं किम् अस्ति इति एकवारं दातव्यमस्ति। अत्र कृष्ण इति प्रातिपदिकं मया दत्तं। कृष्णशब्दस्य यावन्ति रूपाणि वर्तन्ते तेषां समेषां विषये किञ्चित् ज्ञातकामः अस्मि, किन्तु अहं मध्ये विस्मृतवान्। अनन्तरं कदाचित् छात्राय पाठनीयमस्ति, छात्रापि स्वयं द्रष्टुं शक्नुयुः, तदर्थम् एतत् सर्वं निर्मितमस्ति। कृष्ण इति प्रातिपदिकं नाम वर्तते, न पुंलिङ्गे अस्ति इति अहं जानामि। कृष्ण इति शब्दस्य रूपाणि कथं भवन्ति इत्युक्ते कृष्णः कृष्णौ कृष्णाः कृष्णं कृष्णौ कृष्णान् कृष्णेन कृष्णाभ्यां कृष्णैः एवं रूपाणि भवन्ति। आचार्याः सर्वेषामपि धातूनां रूपाणि एवं प्राप्तुं शक्नुमः वा? नाम सन् सन् यक् तस्य आत्मनेपदे कर्मणि इत्येवं सर्वं द्रष्टुं शक्नुमः वा? एवम् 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 एकं निमेषम्। एकं निमेषम् आगच्छामि। अत्र सर्वेषामपि रूपाणां विषये एतत् सर्वं द्रष्टुं शक्नुमः। न केवलम् अकारान्तशब्दस्य एवम् इकारान्तशब्दस्यापि विषये भवन्तः द्रष्टुं शक्नुवन्ति। द्वादितः चुरादिपर्यन्ताः सर्वेपि? न न न न अत्र नौन् जनरेटर् नामरूप न न न न अहं धातुविषये पृच्छामि। तत् पश्यामः, तत् दर्शयामि। आदौ एतस्मिन् विषये पश्यामः। अनन्तरं सर्वा इति शब्दः वर्तते, सर्वनाम वर्तते, स्त्रीलिङ्गे अस्ति इति अहं जानामि। तर्हि एतत् सर्वमपि भवन्तः द्रष्टुं शक्नुवन्ति। एवम् एतत् भवन्तः पश्यन्तु। अनन्तरं क्रियारूपनिष्पादिका विषये एवं पश्यामश्चेत् अत्र कश्चन क्लेशः वर्तते। एकं निमेषम्। नेटवर्क इश्यू वर्तते तत्र सर्वर् मध्ये। एकं निमेषं शेर् करोमि। अत्र पश्यन्तु, प्रयोगः पदी दृश्यते दृश्यते अत्र टूल्स् मध्ये इदं वर्तते, तत्र नामरूप क्रियारूपनिष्पादिका इति वर्तते। तद् यदि भवन्तः पश्यन्ति चेत् अत्र कर्तरि परस्मैपदी, अनन्तरम् आत्मनेपदी, उभयपदी, धातुः, गणः, अर्थः इति। अत्र भूधातुः वर्तते, भूसत्तायाम् इति। अत्र कश्चन क्लेशः वर्तते, न ज्ञायते। वस्तुतस्तु एकनिमिषं, तत्र कार्यं न करोति इति भावयामि। अन्यत् तत्र यन्त्रे क्लेशः नास्ति, इंटरनेट कनेक्शन तत्र क्लेशः वर्तते। यत्र
सर्वर् वर्तते तत्र बहु स्लो वर्तते इदं ओके अत्र क्लेशः अस्ति भोः इतः प्राक् कार्यं करोति स्म अधुना कश्चन क्लेशः वर्तते तत् कः इति न ज्ञायते सारी अस्तु एकं कार्यं कुर्वन्तु भवन्तः इदं तावत् भवन्तः द्रष्टुं शक्नुवन्ति सैट् एतद् वर्तते अत्र एकैकं भवन्तः पश्यन्तु यदि संशयाः सन्ति चेत् तत्र वाट्सप् ग्रूप् अस्ति खलु तत्रापि भवन्तः प्रष्टुमर्हन्ति एवमेव कृत् जनरेटर् तद्धित जनरेटर् एतत् सर्वमपि वर्तते तत्र डिक्षनरी विषये किञ्चित् वक्तव्यं चेत् नालेज् नेट् आफ् अमरकोश इति एकं वर्तते अत्र अमरकोशस्य विषये भवन्तः ज्ञातुं शक्नुवन्ति नाम अधुना हरि इति वर्तते तस्य सम्बन्धाः के वर्तन्ते इति ज्ञातुकामः अस्मि पश्यन्तु हरि इति शब्दः वर्तते खलु कुत्र हरिशब्दस्य विष्णुः अर्थः एवं वायुः अर्थः एतत् सर्वमपि दर्शयति नाम एतत् सर्वमपि वर्तते किन्तु अत्र एतदेव न हरि इत्यस्य अत्र पश्यन्ति चेत् पर्यायवाची शब्दाः वर्तन्ते पदार्थतत्त्वविचारः वर्तते अवयवी कः अवयवाः के वर्तन्ते पराजातिः अपराजातिः जनिजनकभावः एतत् सर्वं ज्ञातुम् इच्छन्ति चेत् भवन्तः द्रष्टुं शक्नुवन्ति पर्यायवाची इति मया अत्र नम् अधुना पश्यन्ति चेत् पश्यन्तु हरि इत्यस्य पर्यायवाचकाः शब्दाः एते वर्तन्ते अत्र सर्पः सिंहः विष्णुः सूर्यः चन्द्रः वायुः यमः इन्द्रः किरणः अश्वः शुकः वानरः मण्डूकः कपिलवर्णः इति एते सर्वेपि पर्यायवाचकाः शब्दाः हरि इत्यस्य एवम् अनन्तरं पदार्थतत्त्वविचारः यदि भवन्तः पश्यन्ति चेत् अत्र पश्यन्तु हरि अत्र कस्मिन् अर्थे सर्पः इत्यस्मिन् अर्थे पदार्थतत्त्वविचारः नाम ऑन्टोलॉजिकल क्लासिफिकेशन इति उच्यते पदार्थः कुत्र अन्तर्भवति हरि इति पदार्थेषु अन्तर्भवति तदपि तत्रापि कुत्र द्रव्येषु द्रव्ये कुत्र पृथिव्याम् अनन्तरं कुत्र इतोपि क्लासिफिकेशन चलसजीवः वर्तते अनन्तरं मनुष्येतरः सर्पः मनुष्येतरः अनन्तरं जन्तुः वर्तते अनन्तरं सरीसृपः इत्येवं क्लासिफिकेशन क्रियते अस्माभिः तस्य ऑन्टोलॉजी इति उच्यते पदार्थतत्त्वविचारः सर्पस्य विषये तर्हि सिंहस्य विषये पदार्थः द्रव्य मनुष्येतरः जन्तुः एतावत् पर्यन्तं समानमेव एवं मनुष्येतरः इति पर्यन्तं समानमेव अनन्तरं स्तनपायी इति एवं यदि विष्णु इति भवन्तः पश्यन्ति चेत् पदार्थः वर्तते द्रव्यं वर्तते आत्मा अनन्तरम् ईश्वरः एवं जीवात्मा न परमात्मा अस्ति अनन्तरम् ईश्वरः अस्ति इति सूर्यः यदि भवन्तः सूर्यं पश्यन्ति सूर्यस्य विषये पश्यन्ति चेत् ऑन्टोलॉजी पदार्थः द्रव्यं तेजः ग्रहः एवं एवं रूपेण अस्माभिः अत्र द्रष्टुं शक्यते क्लेशः अस्ति अत्र यस्य कस्यापि क्लेशः अस्ति चेत् पुनरेकवारं पाठयामि नास्ति नास्ति ज्ञातुं शक्यते हा अनन्तरं अवयवी हरि इत्यस्य अवयवी किं भवति इत्युक्ते अत्र हरि इत्यस्य सूर्यः आदित्यः एतत् सर्वम् अवयवी भवितुम् अर्हन्ति अनन्तरम् अवयवाः के भवन्ति इत्युक्ते
तत्र पश्यन्तु सर्पशरीरम् अवयवः भवितुमर्हति, दंष्ट्राः भवितुमर्हन्ति, सर्पविषास्त्यादि एतत् सर्वम् अवयवः भवितुमर्हन्ति। एतत् साफ्ट्वेर् कुतः मिलति इत्युक्तं महोदय? अत्र पश्यन्तु sanskrit.uhvd.ac.in SCL इति वर्तते, तत्र ग्रुप् स्थापयामि अहं, भवन्तः पश्यन्तु। भवतु। एवम् इदमेव अस्ति अस्य सैट्, द्रष्टुं शक्यते sanskrit.uhvd.ac.in/scl उपरि द्रष्टुं शक्यते, हैलैट् कृतं। द्रष्टुं शक्यते। तद् वस्तुतः अत्र एतत् सर्वमपि वर्तते, भवन्तः एकवारं पश्यन्तु। इतोपि संशयः तत्र टूल्स् मध्ये तत्र समास विश्लेषिका समस्तपदवित्पादिका इति टूल् एकमस्ति किल, तत्र सिद्धान्तकौमुद्यां यानि उदाहरणानि सन्ति तानि सर्वाणि अत्र न दृष्टानि। सर्वाणि तत्र सिद्धान्तकौमुद्याम् उदाहरणानि सर्वाण्यपि तत्र अस्माभिः न स्थापितानि। 500 उदाहरणानि तत्र स्थापितानि, क्वचित् तत्र इम्प्लिमेण्टेशन् विषये अस्माभिः क्लेशः अनुभूतः, तत् सर्वम् अस्माभिः परित्यक्तमस्ति, तत् अग्रे कदाचित् कर्तव्यमस्ति। अनन्तरं वार्तिकानि अधुना न स्वीकृतानि, यतोहि तत्सर्वं एतत् कार्यं कर्तुमेव वर्षत्रयं जातमित्युक्ते तर्हि वार्तिकानि अनन्तरम् इतोपि सुबन्त जनरेटर् एतत् सर्वं कर्तव्यं चेत् इतोपि वर्षचतुष्टयं भवति। तर्हि शोधकार्यं तावत् कर्तुं न शक्यते खलु। अतः सीमा भवति इति हेतुः इतोपि तत् सर्वं कार्यं क्रियमाणमस्ति अधुना। अनन्तरम् एतत् सर्वं भवन्तः पश्यन्तु एकवारं, यदि संशयः सन्ति चेत् पृच्छन्तु मां। तर्हि अस्मिन् पाठे केऽपि संशयः सन्ति चेत् पृच्छन्तु अधुना। इदानीं नास्ति, परन्तु पठनवेलायां भविष्यत्येव, तदानीं फोन् द्वारा संशयनिवारणं कर्तुं शक्यते खलु। तत्र ग्रूप् तावत् वर्तते खलु, ग्रूप् मध्ये भवन्तः डिस्कस् कर्तुं शक्यन्ते। अस्तु। एवम्। जान्वरि मध्ये 2020 जान्वरि मध्ये तस्य अपडेट् कृतमिति द्रष्टुं शक्यते। कस्य? सत्यं 15 जान्वरि 2020 मध्ये अपडेट् कृतम्। एतत् न्यू वर्षन् अस्ति, एतत् भवन्तः उपयोक्तुं शक्नुवन्ति। अस्तु। अपडेट्स् यदा भवन्ति तत् आटोमेटिकली तत्र सैट् मध्ये तत्र अस्माभिः उच्यते। सैट् स्वीक्रियते चेत् अपडेशन् आल्सो तत्र भवतां क्लेशः न भवति, अपडेशन् तत्रैव भवति। अस्तु। भवद्भिः करणसापेक्षः नास्ति। यदि if you want to run these tools offline, so you need some offline मध्ये अपेक्षितं चेत्, ऑफलाइन मध्ये अपेक्षितं चेत् द्रष्टुं शक्यते वा डाउनलोड कृत्वा? डाउनलोड कृत्वा इत्युक्ते तत्र तथा नास्ति, अत्र कश्चन क्रमः वर्तते। भवन्तः मम यन्त्रं दृष्टवन्तः स्युः, मया यद् उपयुज्यते तत् विंडोस् नास्ति, लिनक्स वर्तते। लिनक्स मध्ये एतत् सर्वं सपोर्ट् करोति। कथं मैन्युअल् अपि लिख्यते तदेकवारं पश्यामः, यदा समयः भवति तदा एकवारं पश्यामः कालान्तरे। अस्तु। इतोपि संशयाः सन्ति वा? संशयाः सन्ति चेत् प्रष्टुमर्हन्ति भवन्तः। न सन्ति इति भावयामि। अस्तु, सत्यं सत्यं। संशयः अद्य न सम्भवति, पाठनसमये स्वयं
यदा अध्यायं यदा यदा करोति तदा संशयः आगमिष्यति पाठम्। एवं तदेव भवन्तः यदा पठन्ति अनन्तरं भवतां पठनवेलायां एकेपि संशयाः उद्भवन्ति तर्हि मां तत्र प्रष्टुं शक्ष्यन्ति भवन्तः। तत्र ग्रूप् वर्तते खलु वर्क्शाप् NLP इति, तत्र वाट्सप् माध्यमेन नास्ति चेत् मेल् मध्येपि तत्र मम मेल् ID अपि तत्र अधुना तत्र लिखामि, नाम प्रेषयामि। आचार्याः भवता why Sanskrit computational linguistics इत्यत्र utilization of this Vyakarana and theories for computation for Sanskrit and other languages इति लिखितमस्ति खलु? अदर् लाङ्ग्वेज् इत्युक्ते तत्र एतत् सामान्यतया वयम् एवं पश्यामः खलु, संस्कृतभाषा सर्वासां भाषाणां जननी अस्ति इति सिद्धान्तः अस्माभिः उच्यते खलु। आदौ संस्कृते एतत् सर्वं कृत्वा तदनन्तरं संस्कृतभाषायां ये नियमाः वर्तन्ते, तत्र सिद्धान्ताः वर्तन्ते, किं तेषां सिद्धान्तानाम् अनुप्रयोगः अस्माभिः अन्यासु भाषासु कर्तुं शक्यते वा न वा इत्येतदर्थमपि अस्माभिः एतत् सर्वं द्रष्टव्यम् अस्ति इति मम अभिप्रायः। तादृशं सर्वम् इदानीं किमपि कृतमस्ति वा? किमपि इत्युक्ते तत्र तेलुगुभाषायां तावत् संस्कृतभाषायां पार्सर् निर्मितं खलु, कर्ता कर्म एतत् सर्वं तत्र सम्बन्धानां तत् सर्वं दृष्टं खलु अस्माभिः प्राक्। तद्वत् तेलुगुभाषायाः विषयेपि अस्माभिः किञ्चित् कृतं। तेलुगुभाषायां तावत् बालव्याकरणम् इति एकं पुस्तकम् अस्ति, तत्र तदा 17th वा 18th सेञ्चुरी मध्ये तत् लिखितमस्ति। तत् स्वीकृत्य अस्माभिः नियमाः लिखिताः तत् पुस्तकम् आधारीकृत्य। तत् कथमित्युक्ते तत्र बैक्ग्रौण्ड् इदमेव आसीत् अस्माकं संस्कृतभाषा एव, तत्र संस्कृतव्याकरणमेव मनसि निधाय तत्सर्वमपि लिखितमस्ति। अतः यद् आदौ वर्तते संस्कृतभाषायां तस्यैव अन्यासु भाषासु अस्माभिः इम्प्लिमेण्ट् क्रियते इति। तेलुगुभाषा व्याकरणं संस्कृते लिखितमस्ति खलु? नास्ति, तेलुगुभाषायां लिखितमस्ति। नास्ति, तेलुगुभाषायामेव लिखितमस्ति। तत्र संस्कृत नाम प्रत्ययाः इतस्ततः भिद्यन्ते तावदेव, भवन्तः सर्वेपि जानन्ति एव। तत्र कारकप्रकरणम् इति वर्तते, एवम् आच्छिक समासपरिच्छेद तत्र तत्सम तद्भव एतेषां विषये तत्र सम्यक् सुष्ठु निरूपितं तैः। तत्र बालव्याकरणम् इति, अनन्तरं प्रौढव्याकरणम्, अनन्तरम् आन्ध्रशब्दचिन्तामणि इति एतत् सर्वमपि 11th सेञ्चुरी मध्ये लिखितमस्ति। प्राचीनव्याकरणानि वर्तन्ते, तेषां सर्वेषामपि तत्र अधुना पश्यन्तु, संस्कृतभाषा तावत् अत एव संस्कृतभाषा इति उच्यते, अनवर्थ संज्ञा, एवं खलु? किन्तु अन्यासां भाषाणां विषये तथा नास्ति। सर तेलुगु भाषायाम् उत्तमपुरुष मध्यमपुरुष प्रथमपुरुष भेदाः सन्ति एव खलु? नीवु उच्चावा मीरु उच्चारा इत्यादि तत्सर्वं वर्तते आचार्य। किन्तु मया एवम् उच्यते, तत्र भाषायां तावत् तत्र संस्कृतभाषा, I cannot say that it is a stagnant language, but you can say it is a refined language, purified language, right? संस्कृतभाषा इति। किन्तु तेलुगुभाषा वा भवतु, कन्नड, मलयाळ 11th सेञ्चुरी मध्ये या भाषा आसीत् तद् अधुना भवद्भिः उपयुज्यते चेत् कोऽपि न अवगच्छति। नाम तस्मिन् समये यत् व्याकरणं लिखितं तत् तस्मिन् समये या भाषा आसीत् तस्मिन् विषये अस्माभिः वक्तुं शक्यते। किन्तु 11th सेञ्चुरी मध्ये व्याकरणं किम् अधुना उपयोगः भवतु इत्युक्ते तत् वक्तुं न शक्यते। एवं सत्यम्। अतः एतत् सर्वमपि यतोहि भाषा परिवर्त्यमाना वर्तते। संस्कृतभाषाविषये तथा नास्ति, किन्तु वर्तते। कथमित्युक्ते तत् संस्कृतमिति नास्ति, तस्य अन्यत् नामधेयम् अस्माभिः दातव्यमस्ति। यतोहि केचन अधुना प्रादेशिकभाषा प्रभावात् किमपि लिखन्तः सन्ति, तत् वस्तुतस्तु न युज्यते। अतः तद् संस्कृतमिति वक्तुं न शक्यते, तद् प्राकृतवत् भवेत्। संस्कृतमिति वक्तुं न शक्यते। अन्या या कापि संज्ञा भवितुम् अर्हति संस्कृतमिति न इति ममापि अभिप्रायः स एव। सत्यम्। एवम्। अतः इतोपि संशयाः? सर, यद् तमिळ् भाषायां तु तत्र वर्गेषु
द्वे अक्षरे एव स्तः खलु इत्युक्ते कवर्गे का ङा इति भवेत् चवर्गे च ञा इति भवेत् मध्ये यानि एवं खर अधिकर घोष मृदुघोषादिकं तत्र नास्ति खलु तमिळ् भाषायां तर्हि तत् कथं योजयितुं शक्यते इति तत् कथं योजयितुं शक्यते इत्युक्ते कुत्र योजनीयमस्ति इत्युक्ते ट्रान्स्लिट्रेशन् करणसमये इत्युक्ते संस्कृतभाषायाः तमिळ् भाषायां प्रति कदाचित् क्रियते तर्हि तत्र वर्गेषु बहूनि अक्षराणि सन्ति तर्हि मया इतः प्राक् कदाचित् 10 वर्षेभ्यः प्राक् तत्र तमिळ् भाषायाम् एकं पुस्तकं दृष्टमस्ति तत्र लिप्यां तावत् का 1 का 2 का 3 इति किमपि लिखितवन्तः तद्वत् अस्माभिः किमपि लेखनीयमस्ति अस्तु तर्हि कार्यशाला नाम 10 दिनात्मिका कथम् आसीत् सर्वेभ्यः स्वागतम् इदानीम् अस्माकं कार्यशालायाः समापनकार्यक्रमेषु वयं चलामः प्रथमं तावत् अहं चिन्तयामि अस्माकं प्राचार्य आगमिष्यामि इत्युक्तवती आसीत् परम् इदानीं सा तत्र आतुरालये तत्र वैद्यं द्रष्टुम् आतुरालयम् अगच्छत् अतः इदानीम् आगन्तुं न शक्नोमि इति इदानीं मां सूचितवती अतः अस्माकं वैस् प्रिन्सिपल् स्थानम् अलङ्करोति अस्माकम् अजयकुमार महाशयः ते तु अत्र सन्ति ते अस्य कार्यक्रमस्य आध्यक्षं निर्वक्ष्यति प्रथमं तावत् अहं चिन्तयामि अत्र स्वागतादिभाषणस्य आवश्यकता नास्ति इत्यहं चिन्तयामि अतः अत्र कार्यशालायां भागं स्वीकृतवन्तः अध्यापकाः सन्ति ते स्वीयम् अनुभवम् इदानीं अत्र वदन्तु इति अहं प्रथमं प्रार्थयामि द्वित्राः अथवा पञ्चशाः अत्र स्वीयम् अनुभवम् अत्र अस्मान् अत्र सूचयन्तु इत्यहं प्रथमं वदामि अजयकुमार महाशयः श्रूयते किल श्रूयते भवान् तु अध्यक्षः अस्तु इदानीं कार्यक्रमस्य अध्यक्षपदम् अलङ्करोति अस्माकं अजयकुमार महाशयः तदर्थं तान् अहम् अत्र निमन्त्रयामि अस्य प्रथमं तावत् अहं चिन्तयामि द्वित्राः स्वीयम् अनुभवं प्रकटयन्तु इति प्रथमं कः नाम न वदामि नाम न आह्वयामि यः सन्नद्धः सः आगत्य आम् अस्तु अस्तु सङ्गमेशमहोदयः मम गुरुनाथः मम आचार्यवर्यः सङ्गमेशमहोदयः महान् सन्तोषः अतीव समीचीनमासीत् इदं अत्र संसाधिनी मध्येपि बहु कार्यं कृतमस्ति युष्माभिः इति महान् प्रमोदः किन्तु मम अत्रापि अहमपि अन्यस्यां कार्यशालायाम् आसं सप्ताहद्वयं तावत् ततः अधिकम् अत्र अस्यां कार्यशालायां भागं स्वीकृत्य प्रश्नोत्तरादिकं कर्तुं न मया शक्तम् अतः तथापि सर्वं शृण्वन् एव आसं बहु समीचीनम् अहं पूर्वमपि भवतः कक्षायां भागं स्वीकृतवान् आसं पूर्वं बहु समीचीनं किन्तु मम एकः प्रश्नः संस्कृतविषये इदानीं गूगल् डॉक्स् मध्ये केवलं संस्कृतम् एव नास्ति अखिलाः लोकभाषाः तत्र सन्ति तत्र वाय्स् टैपिङ्ग् कर्तुं संस्कृतं नास्ति इदानीम् आण्ड्राय्ड् मध्येपि संस्कृतं नास्ति अन्याः भाषाः भारतीयभाषाः सर्वाः सन्ति तत्र किन्तु तत्र एवं वयं वदामः सर्वदा संस्कृतं लोकभाषा इति किन्तु एवं टेक्नालजि मध्ये संस्कृतस्य
तावत् स्थानम् इदानीमपि न लब्धम् इति मन्ये। तदर्थम् अस्माभिः न मया किं कर्तव्यमिति मया न ज्ञायते, किन्तु भवादृशैः तत्र किञ्चित् कृत्वा गूगल् डॉक्स् मध्ये वा आण्ड्राय्ड् मध्ये वा संस्कृतस्यापि नाम भवतु तत्र। इदानीं आण्ड्राय्ड् मध्ये अपि संस्कृतलेखनसमये तत्र हिन्दी एव उपयुज्यते अस्माभिः, तदानीं सन्धिविषये काचन समस्या जायते। भवादृशैः तत्र किञ्चित् तत्र ये तत्र गूगल् मध्ये वा भवतु तादृश विश्वे ये तत्र कार्यकर्तारः तेषां श्रद्धायां तेषां एषः विषयः भवादृशैः उन्नयः इति मम प्रार्थना अस्ति। तत् NLP विषये इदानीं सर्वकलाशालायां NLP विषये किञ्चित् पाठनं कुर्वन् अस्मि। तदर्थमपि बहु उपकाराय अभवत् भवताम् इयं कक्षा। महान् सन्तोषः, महान् धन्यवादः। पुनरपि यदा ज्योत्स्नादिभिः यदा उक्तम्, अस्माकं तु कम्प्यूटर् विषये टेक्निकल् स्किल् अति न्यूनम्, अतः NLP इति साङ्केतिकतया तत्सर्वं ज्ञातुम् अस्माभिः किञ्चित् क्लेशः अनुभूतः, कश्चन क्लेशः अनुभूतः। तथापि व्याकरणदृष्ट्या कार्यमपि इदानीं पाठयामः, तदानीं व्याकरणदृष्ट्या बहु सुकरं, किन्तु तत्र टेक्निकलि क्लेशः वर्तते एव। तथापि इदानीम् अपि परिश्रमं कुर्वन्तः वयं। महान् सन्तोषः। NLP विषये अस्माकं तात्पर्यम् इच्छा इदानीं वर्धिता वर्तते। महान् सन्तोषः। अन्यः अत्र केरला अन्येभ्यः राज्येभ्यः आगताः सन्ति। अत्र 50 जनाः अत्र रजिस्ट्रेशन् कृतवन्तः। इदानीं तु 20 जनाः अत्र सन्ति। अस्तु, अहं श्रीगणेशः। पवनकुमार आचार्याम् अभिवन्दे। तेषां सहकारवशात् अद्य अस्माभिः NLP विषये किञ्चित् ज्ञातमस्ति। एवम् अस्मभ्यम् अयं कठिनः विषयः आसीत्, तं विषयम् अतीव सरलया शैल्या ते निरूपितवन्तः, एवम् अस्माकम् इच्छाम् अभिवर्धितवन्तः। अतः अवश्यं वयम् उपकृताः स्मः। अतः पुनः अपि तेभ्यः नमस्कारं समर्पयामि। अस्तु, धन्यवादाः आचार्यः। अनन्तरं अस्मत् महाविद्यालये अध्यापकाः सन्ति बहवः। ते तु वक्तुमर्हन्ति। दशदिनानि एव व्यतीतानि, परन्तु शतदिनात्यधिकं व्यतीतानि इति परिचयः सञ्जातः। न केवलं संस्कृतविषये अपि तु आङ्ग्लविषये, तेलुगुविषये इत्यादि भाषासु नैपुण्यम् अस्ति इत्यतः कक्षा बहु समीचीना आसीत्। इतः परमपि महोदयानां कक्षा आगामिनि संवत्सरे अपि भवितुं यत्नः क्रियताम् इति संघाटकान् अभ्यर्थयामि। धन्यवादाः। अस्मत् महाविद्यालये IQAC इति एका संस्था वर्तते। तया संस्थया कार्यशाला इयम् आयोजिता। IQAC संस्थायाः संयोजकः अत्र अस्ति, अजयकुमार महाशयः। इतः परं ज्योत्स्ना टीचर् किमपि वक्तव्यमस्ति? सत्यं अस्तु, पवनकुमारम् आचार्यं नौमि। अवश्यं अस्मभ्यम् एतत् सिलेबस् मध्ये इदानीम् आगतमस्ति इति कृत्वा अवश्यम् अस्मभ्यम् एतत् उपकाराय भवति। महान् सन्तोषः। कालो न यातो वयमेव याताः इति अनुभवेन वयं भवतां कक्षायाम् उपविष्टवन्तः। किन्तु इतोपि संशयाः भवितुम् अर्हन्ति। अवश्यं भवतां सकाशमेव वयम् आगमिष्यामः। सर्वदा भवतां साहाय्यम् अस्मिन् विषये प्रार्थये।
अवश्यं धन्यवादाः। वयं सम्यक् भवतां सकाशात् पठितवन्तः। धन्यवादाः। धन्यवादाः। इतः परं कोऽपि नास्ति अथवा कापि नास्ति? अस्तु अजिकुमारमहाशयः, तर्हि कार्यक्रमस्य नास्ति अस्तु पवनकुमारमहाशयं प्रार्थयामः यत् अध्यापनविषये स्वकीयमनुभवम् अत्र वदतु इति। आचार्यः, चित्राणि वाक्यानि। नमस्कारः। अत्र आदौ अहं अजयकुमार महोदयम् अनन्तरं उदयकुमार महोदयम् अनन्तरम् अन्ये ये अध्यापकाः वर्तन्ते तान् सर्वान् अहं तेभ्यः सर्वेभ्यः अहं धन्यवादान् समर्प्य नाम अमुम् अवकाशं मह्यं दत्तवद्भ्यः